प्रेमी भक्तजनों को सप्रेम नमस्कार। आपके लिए प्रस्तुत है कनक धारा स्तोत्र। आपको हमारी वीडियोज समय से मिलती रहें, इसके लिए चैनल को सब्सक्राइब कर बेल का आइकन दबाएं। और यदि आपको हमारी वीडियोज अच्छी लगती हों तो उसे लाइक और शेयर करें। धन्यवाद। कनक धारा स्तोत्र के बारे में ऐसी मान्यता है कि इसको 6 महीने तक प्रतिदिन 18 बार सुनने या पढ़ने से जीवन में अपार धन वैभव समृद्धि की प्राप्ति होती है। इसकी 9 आवृत्तियां आपके लिए प्रस्तुत हैं। आप इसकी 9 आवृत्तियां सुबह शाम 2 बार सुनकर 18 आवृत्तियां पूरी कर सकते हैं। धन्यवाद। कनक धारा स्तोत्र। अंगं हरे पुलक भूषण माश्रयन्ति भृंगांगनेव मुकुलाभरणं तमालम् अंगीकृताखिल विभूतिरपांगलीला मांगल्यदास्तु मम मंगल देवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर् मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर संभवाया आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनीकपक्षमनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदा लिललितोरसिकैटभारेः धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमतः खलु यत् प्रभावात् माङ्गल्यभाजि मधुमातिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालय कन्यकाया विश्वामरेन्द्रपदवी भ्रमदानदक्षम् आनन्दहेतुरधिकं मुर्विद्विषोऽपि ईसन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्मपनीयचिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः गिरिदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताया तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रानिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै
नमोस्तु नारायण वल्लभायै, नमोस्तु हेमाम्बुजपीठिकायै, नमोस्तु भूमण्डलनायकायै, नमोस्तु देवादिदयापरायै, नमोस्तु शारङ्गयुद्धवल्लभायै, नमोस्तु देव्यै भृगुनन्दनायै, नमोस्तु विष्णोरुषिस्थितायै, नमोस्तु लक्ष्म्यै कमलालयायै, नमोस्तु दामोदरवल्लभायै, नमोस्तु कान्त्यै कमलेक्षणायै, नमोस्तु भूत्यै भुवनप्रसूत्यै, नमोस्तु देवादिभिरर्चितायै, नमोस्तु नन्दात्मजवल्लभायै, सम्पत्कराणि सकलेन्द्रियनन्दनानि, साम्राज्यदानविभवानि सरोरुहाक्षि, त्वद्वन्दनानि दुरिताहरणोद्यतानि, मामेव मातरनिशं कलयन्तु मान्यै, यत्कटाक्षसमुपासनाविधेः सेवकस्य सकलार्थसम्पदः, सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे, भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्ट, स्वरवाहिनी विमलचारुजलाप्लुताङ्गीं, प्रातर्नमामि जगतां जननीमशेषं, लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं, कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः, अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः, स्तुवन्ति ये स्तुतिभिरन्वहं, त्रयीमयीं त्रिभुवनमातरं रमां, गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभावितास्याः, देवी प्रसीद जगदीश्वरी लोकमातः, कल्याणगात्री कमलेक्षणजीवनाथे, दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गैः। अङ्गं हरे पुलकभूषणमाश्रयन्ति, भृङ्गाङ्गनेव मुकुलाभरणं तमालम्, अङ्गीकृताखिलविभूतिरपाङ्गलीला, माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधति वदने मुरारे, प्रेमत्रपा प्रणिहितानि गतागतानि, मालादृशोर्मधुकरीव महोत्पलेया, सा मे श्रियं दिशतु सागरसम्भवाया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम्, आनन्दकन्दमनिमेषमनङ्गतन्त्रम्, आकेकरस्थितकनिनीकपक्षमनेत्रं, भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः, बाह्वन्तरे मधुजितः श्रितकौस्तुभेया, हारावलीव हरिनीलमयी विभाति, कामप्रदा भगवतोऽपि कटाक्षमाला, कल्याणमावहतु मे कमलालयाया। कालाम्बुदा लिललितोरसिकैटभारेः, धाराधरे स्फुरति या तडिदङ्गनेव, मातुः समस्तजगतां महनीयमूर्तिः, भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत् प्रभावात्, माङ्गल्यभाजि मधुमातिनि मन्मथेन, मय्यापतेत्तदिह मन्थरमीक्षणार्धं, मन्दालसं च मकरालय कन्यकाया। विश्वामरेन्द्रपदवी
भ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईसन्निषीदतु मयि क्षणमिक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विषण्णे दुष्कर्मघर्मपनीयचिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः गिरिदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताया तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रानिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारङ्गयुद्धवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्यै यत्कटाक्षसमुपासनाविधे सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषं लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मिभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभावितास्याः देवी प्रसीद जगदीश्वरी लोकमातः कल्याणगात्री कमलेक्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गैः अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला
माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधति वदने मुरारे, प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया, सा मे श्रियं दिशतु सागरसम्भवाया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम्, आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनिनीकपक्षमनेत्रं, भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाह्वन्तरे मधुजितः श्रितकौस्तुभेया, हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला, कल्याणमावहतु मे कमलालयाया। कालाम्बुदा लिललितोरसिकैटभारेः, धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः, भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत् प्रभावात्, माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्यापतेत्तदिह मन्थरमीक्षणार्धं, मन्दालसं च मकरालयकन्यकाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम्, आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्धम्, इन्दीवरोदरसहोदरमिन्दिराया। इष्टाविशिष्टमतयोऽपि यया दयार्द्र, दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां, पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः। दद्यादयानुपवनो द्रविणाम्बुधाराम्, अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्मपनीयचिराय दूरं, नारायण प्रणयिनी नयनाम्बुवाहः। गिरिदेवतेति गरुडध्वजसुन्दरीति, शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थिताया, तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै, रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रानिकेतनायै, पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै, नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै, नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै, नमोऽस्तु भूमण्डलनायकायै। नमोऽस्तु देवादिदयापरायै, नमोऽस्तु शारङ्गयुद्धवल्लभायै। नमोऽस्तु देव्यै भृगुनन्दनायै, नमोऽस्तु विष्णोरुरसिस्थितायै। नमोऽस्तु लक्ष्म्यै कमलालयायै, नमोऽस्तु दामोदरवल्लभायै। नमोऽस्तु कान्त्यै कमलेक्षणायै, नमोऽस्तु भूत्यै भुवनप्रसूत्यै। नमोऽस्तु देवादिभिरर्चितायै, नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि, साम्राज्यदानविभवानि सरोरुहाक्षि। त्वद्वन्दनानि
दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्यै। यत्कटाक्षसमुपासनाविधे सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषं लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः। स्तुवन्ति ये स्तुतिभिर्मिभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। देवी प्रसीद जगदीश्वरी लोकमातः कल्याणगात्री कमलेक्षणजीवनाथे। दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गैः। अङ्गं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनिनीकपक्षमनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदा लिललितोरसिकैटभारेः धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालय कन्यकाया। विश्वामरेन्द्रपदवी भ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विषण्णे। दुष्कर्मघर्मपनीयचिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः।
गिरिदेवतेति गरुड़ध्वज सुंदरीति शाकंभरीति शशिशेखरवल्लभेति सृष्टि स्थिति प्रलय केलिषु संस्थिताया तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रानिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारङ्गयुद्धवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्यै यत्कटाक्षसमुपासनाविधेः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषं लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मिभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभावितास्याः देवी प्रसीद जगदीश्वरी लोकमातः कल्याणगात्री कमलेक्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गैः अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनीकपक्षमनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा
भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदा लिललितोरसिकैटभारेः धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमतः खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालय कन्यकाया विश्वामरेन्द्रपदवी भ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईसन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टराया दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्मपनीयचिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः गिरिदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताया तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रानिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारङ्गयुद्धवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्यै यत्कटाक्षसमुपासनाविधेः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषं लोकाधिनाथगृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः
स्तुवन्ति ये स्तुतिभिर्मिभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभावितास्याः देवी प्रसीद जगदीश्वरी लोकमातः कल्याणगात्री कमलेक्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गैः अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनीकपक्षमनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदा लिललितोरसिकैटभारेः धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमतः खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालय कन्यकाया विश्वामरेन्द्रपदवी भ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईसन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्मपनीयचिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः गिरिदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताया तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रानिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै
नमोस्तु शारङ्गयुद्धवल्लभायै, नमोस्तु देव्यै भृगुनन्दनायै, नमोस्तु विष्णोरुरसिस्थितायै, नमोस्तु लक्ष्म्यै कमलालयायै, नमोस्तु दामोदरवल्लभायै, नमोस्तु कान्त्यै कमलेक्षणायै, नमोस्तु भूत्यै भुवनप्रसूत्यै, नमोस्तु देवादिभिरर्चितायै, नमोस्तु नन्दात्मजवल्लभायै, सम्पत्कराणि सकलेन्द्रियनन्दनानि, साम्राज्यदानविभवानि सरोरुहाक्षि, त्वद्वन्दनानि दुरिताहरणोद्यतानि, मामेव मातरनिशं कलयन्तु मान्यै, यत्कटाक्षसमुपासनाविधेः सेवकस्य सकलार्थसम्पदः, सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे, भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्ट, स्वरवाहिनी विमलचारुजलाप्लुताङ्गीं, प्रातर्नमामि जगतां जननीमशेषं, लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं, कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः, अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः, स्तुवन्ति ये स्तुतिभिर्मिभिरन्वहं, त्रयीमयीं त्रिभुवनमातरं रमां, गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। देवी प्रसीद जगदीश्वरी लोकमातः, कल्याणगात्री कमलेक्षणजीवनाथे, दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गैः। अङ्गं हरे पुलकभूषणमाश्रयन्ती, भृङ्गाङ्गनेव मुकुलाभरणं तमालम्, अङ्गीकृताखिलविभूतिरपाङ्गलीला, माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधति वदने मुरारे, प्रेमत्रपा प्रणिहितानि गतागतानि, मालादृशोर्मधुकरीव महोत्पलेया, सा मे श्रियं दिशतु सागरसम्भवाया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम्, आनन्दकन्दमनिमेषमनङ्गतन्त्रम्, आकेकरस्थितकनिनीकपक्षमनेत्रं, भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः, बाह्वन्तरे मधुजितः श्रितकौस्तुभेया, हारावलीव हरिनीलमयी विभाति, कामप्रदा भगवतोऽपि कटाक्षमाला, कल्याणमावहतु मे कमलालयाया। कालाम्बुदा लिललितोरसिकैटभारेः, धाराधरे स्फुरति या तडिदङ्गनेव, मातुः समस्तजगतां महनीयमूर्तिः, भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात्, माङ्गल्यभाजि मधुमातिनि मन्मथेन, मय्यापतेत्तदिह मन्थरमीक्षणार्धं, मन्दालसं च मकरालय कन्यकाया। विश्वामरेन्द्रपदवी भ्रमदानदक्षम्, आनन्दहेतुरधिकं मुरविद्विषोऽपि,
ईशन्निषीदतु मयि क्षणमिक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विषण्णे दुष्कर्म घर्मपनीयचिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः गिरिदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टि स्थिति प्रलय केलिषु संस्थिताया तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रानिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारङ्गयुद्धवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसि स्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्यै यत्कटाक्षसमुपासनाविधेः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्ट